गुरुभ्यो नमः. सर्वेभ्यः नमस्काराः. Hope you all had a safe and happy Deepavali. So we will begin by chanting. I will be chanting the entire Bhumi Varga once. Then, unfortunately, Mahodaya is busy today also. So we will do a practice session and then we have a few exercises for you all. That is more like a revision. So you can take turns, raise your hands, and we will be able to answer those questions. अथ अमरकोशः यस्य ज्ञानदया सिन्धोरगाधस्य नघा गुणाः सेव्यतामक्षयो धीराः षष्टियै चामृताय च समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम् प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुंनपुंसकं ज्ञेयं तद्विशेषविधेः क्वचित् भेदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमाद्धृते त्रिलिङ्ग्यान् त्रिष्विति पदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिन पूर्वभाक् अथ द्वितीयकाण्डम् वर्गाः पृथ्वीपुरक्ष्माभृद्वनौषधिमृगादिभिः नृब्रह्मक्षत्रविच्छूद्रैः साङ्गोपाङ्गैरिहोदिताः अथ भूमिवर्गः भूर्भूमिरचलानन्ता रसा विश्वम्भरा स्थिरा धराधरित्री धरणिः क्षोणिर्ज्याकाश्यपि क्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही गोत्राकुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरिला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूषः क्षारमृत्तिका ऊषवानूषरोद्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वेखिला प्रहते समे त्रिष्वथो जगती लोको विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छदेशस्यान्मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिर्मध्यं विन्ध्यहिमालयोः निवृज्जनपदो देशविषयौ तूपवर्तनम् त्रिष्वा गोष्ठान्नडप्राये नड्वान्नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे शाद्वलशादहरिते सजम्बाले तु पङ्किलः जलप्रायमनूप
स्यात् पुंसि कच्छस्तथा विधः स्त्रीशर्करा शर्करिलः शार्करः शर्करावति देश एवादिमावेव मुन्नेयास्सिकतावति देशो नद्यम्बुवृष्ट्यम्बु सम्पन्नव्रीहिपालितः स्यान्नदी मातृको देवमातृकश्च यथाक्रमम् सुराग्निदेशे राजन्वान् सत्ततोऽन्यत्र राजवान् गोष्ठं गोस्थानकं गौष्ठीनं भूतपूर्वकम् पर्यन्तभूः परिसरः सेतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुन्नपुंसकम् अयनौ वर्त्ममार्गाध्वपन्थानः पदवीसृतिः सरणिः पद्धतिः पद्या वर्तन्येकपदीति च अतिपन्थाः सुपन्थाश्च सत्पथश्चार्चिते ध्वनि व्यध्वो दुरध्वो विपथः कदध्वाकापथः समाः अपन्थास्त्वपथन्तुल्ये शृङ्गाटकचतुष्पथे प्रान्तरन्दूरशून्योध्वा कान्तारं वर्त्मदुर्गमम् गव्यूतिस्त्रीक्रोशयुगं नल्वः किष्कुचतुश्शतम् घण्टापथः संसरणं तत्पुरस्योपनिष्करम् द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमी च रोदसी दिवस्पृथिव्यौ गञ्जातु रुमास्याल्लवणाकरः इति भूमिवर्गः। इदानीं ये वक्तुम् इच्छन्ति प्लीज रेज योर हैंड्स। So each person can read 10 lines. Adarsh Mahodaya. नमस्ते महोदय। नमस्ते। भूर्भूमिरचलानन्तारसा विश्वम्भरा स्थिरा धरित्री धरणिः क्षोनिर्ज्याकाश्यपि क्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरीला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूषः क्षारमृत्तिका ऊषवानुषरोद्वावप्यन्यलिङ्। महोदय 10 lines only. धन्यवादः। धन्यवादः, उत्तमं महोदय। विहान पुराणिक महोदय। ऊषवानुषरोद्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वे किला प्रहते समे त्रिष्वथो जगति लोकः विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः प्राक् दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छदेशस्यान्मध्यदेशस्तु मध्यमः
आर्यावर्तः पुण्यभूमिर्मध्यं विन्ध्यहिमालयोः निवृज्जनपदो देशविषयौ तूपवर्तनं दृष्ट्वा गोष्ठान्नडप्रायेण नड्वान् इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे. Uttamam. Very good, Rihan. Astu. Arun Kumar Tangavel Mahodaya. Yeah, can you hear me, madam? Yes, Mahodaya. I have changed my headset actually. Is my mic too loud or is it too soft? It is perfect. Perfect. Okay, ma'am. Thank you. Shall I start chanting? Yes, please. Okay, ma'am. Shadvala Shada Harite Sajambale tu Pankilaha Jalapraya Manupam Syat Pumsikachas Tatha Vidaha Three Sharkara Sharkarilaha Sharkara Sharkaravati Desha Evadi Mavevam Unneya Shikatavati Desho Nadyambu Vrishtyambu Sampanna Vrihipalitaha Syanadi Matruko Deva Matrikascha Yathakramam Surangi Deshe Rajanman Syat Tato Netra Rajavan Gosthang Gosthanakantatu Gaushtinam Bhutapurvakam Paryanta Bhuf Parisaraha Seturalau Striyam Puman Vamalurascha Nakuscha Valmikam Punnapunsakam Ayanam Vatma Magadhva. Mahodaya? Yes, ma'am. At 10 lines only. Dhanyavada. Okay, ma'am. Thank you. Looks like you have memorized it, right? Yes, ma'am. Very good, Mahodaya. Dhanyavada. Thank you. Mohini, Bhagini. Can you hear me? Yes, I can. Yes. Okay. Ayanam Vartma Margadvap Thanaf Padavi Sritihi Sarani Paddhatif Padya Vartanye Kapaditi Cha Ati Panthascha Satpantharchite Dhvanim Satpathashcharchite dhvani. Satpathashcharchite Dhvanim Vyatvo Duratvo Vipatha Kadatvakapatha Samaha Apanthastva Shringatakachatushpathe Prantarandura Shunyodva Kantaram Vartma Durgamam Gavyuthistrikoshayugan Kroshayugam Nalvah Kashkuchatushatam Nalvah Kishkuchatushatam Ghantapatha Saranan Purasyopanishkaram Dyava Prithivyo Rodasyo
द्यावा भूमि च रोदसीं दिवस्पृथिव्यौ गञ्जातु रुमस्याल्लवणाकरः इति भूमिवर्गः. Uttamam Bhagini. Can I ask in the line 37 why the anuswar kroshayugan is not na, is not pronounced as na, because na is following. Understood. Because of the Parasavarna Sandhi, right? Yes. Yes, yes. Krosha Yugan Nalvah Kishku Chatushatam. Yes. That is correct. Yes. Okay, thank you. Lata Bhagini. We will start from the beginning. Bhagini, can you read this shloka also along with the 10 lines? अस्तु भगिनि. वर्गाः पृथिवी पुरक्ष्मा पृथ्वनौषधिमृगादिभिः नृब्रह्म क्षत्रविच्छूद्रैः साङ्गोपाङ्गैरिहोदिताः. अथ भूमिवर्गः भूर्भूमिरचलानन्ता रसा विश्वम्भरा स्थिरा धराधरित्री धरणिः क्षोणिर्जाकाश्यपी क्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरिला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूषः क्षारमृत्तिका. अस्तु. धन्यवादः भगिनी. उत्तमं. त्रेता राजगोपाल. Namaste. Can you hear me? Yes, please. Yeah. ऊषवानोषरो द्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वेखिला प्रहते समे त्रिष्वथो जगति लोको विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छदेशस्यात् मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः मध्यं विन्ध्य हिमालयोः निवृज्जनपदो देशविषयौ तूपवर्तनम् त्रिष्वगोष्ठान्नडप्राये नड्वान्नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे. धन्यवादाः. धन्यवादः. धन्यवादः भगिनी. उत्तमम्. सीतारामन् महोदय. नमस्ते. नमस्ते महोदय. शाद्वलशादहरिते सजम्बाले तु पङ्किलः जलप्रायमनूपं स्यात् पुंसि कच्चस्तथाविधः स्त्रीशर्करा शर्करिलः शर्करावती देश एव
देश एवादिमावेव मुन्नीयासि कथावति देशे नद्यम्बुवृष्ट्यम्बु सम्पन्नव्रीहिपालितः स्यान्नदी मातृको देव मातृकश्च यथाक्रमम् सुराज्ञिदेशे राजन्वान् स्यात् ततोऽन्यत्र राजवान् गोष्ठं गोस्थानगन्तत्तु गौष्टिनं भूतपूर्वकं पर्यन्तभूः परिसरः सेतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुन्नपुंसकम् धन्यवादः धन्यवादः महोदय. Just a minute. Sarita Singh Bhagini. Hello, namaste. Namaste. Please start, Bhagini. Ayanam vartma margadhvapanthanah padvisritihi saranihi padhati padya vartanyeka kapaditi cha atipantha supanthascha satpathascharchite dhvani vyadhvo duradhvo vipatha kadadhva kapatha samah अपंथान् स्वपथं तुल्ये शृंगाटकचतुष्पथे प्रान्तारं दूरशून्योध्वा कान्तारं वर्त्मदुर्गमम् गव्यूति श्रीक्रोशयुगं नल्वः किष्कुचतुश्शतम् घण्टापथ संसरणं तत्पुरस्योपनिष्करम् द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमि च रोदसी दिवस्पृथिव्यौ गञ्जातु रुमास्यालवणाकरः इति भूमिवर्गः. धन्यवादः. धन्यवाद भगिनी, धन्यवाद. We'll just do one round so that all of them get a chance. Shantala Bhagini. Ram. Please start with the this shloka. Shloka. Varga पृथिवी पुरक्ष्मा भृद्वनौषधी मृगादिभिः निर्ब्रह्म क्षत्र विच्छूद्रैः नुब्रह्मक्षत्रविच्छूद्रैः साङ्गोपाङ्गैरिहोदिताः अथ भूमिवर्गः भूर्भूमिरचलानन्ता विश्वम्भरा स्थिरा धराधरित्री धरणिः क्षोणिर्ज्या काश्यपेक्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथिवी पृथ्वीक्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरिला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादोषः क्षारमृत्तिका ऊषवान्. धन्यवादः भगिनी. धन्यवादः, क्षम्यता. चिन्ता नास्ति. सीतारामन् महोदय. Mहोदय, chanted already. Oh,
Your hand was raised. I'll stop it. अस्तु हिरण्मयी भगिनी. ऊषवानुषरोद्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वेखिला प्रहते समे त्रिष्वथो जगति लोको विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावस्यास्तु यो वधेः शरावत्यास्तु यो वधेः देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छदेशस्यान्मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिर्मध्यं विन्ध्य हिमालयोः निवृज्जनपदो देशविषयौ तु पवर्तनम् त्रिष्वागोष्ठान्नडप्राये नड्वान् नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे. धन्यवादाः. उत्तमम्. अमिता भार्गव. नमस्ते. नमस्ते भगिनी. शादवल्लशादहरिते सज्जं बाले तु पङ्किलः जलप्रायमनूपं स्यात् पुंसि कच्छस्तथा विदाः स्त्रीशर्करा शर्करिल्ला शर्करावती देश एवादिमावेवम् उन्नेयासिकतावती देशो नद्यभुवृष्टम्भु सम्पन्न व्रीहिपालिताः देशो नद्यम्बु वृष्ट्यम्बु सम्पन्नव्रीहिपालितः देशो नद्यभु वृष्ट्यम्बु सम्पन्नव्रीहिपालितः स्यान्नदी मातृको देव मात्रकश्च यथाक्रमम् सुरागी देशे राजन्वान् स्यात्ततोऽन्यत्र राजवान् गोष्ठं गोस्थानकं तत्तु गौष्ठीनं भूतपूर्वकम् पर्यन्तु भूः परिसरस्येतु रालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुन्नपुंसकम् अयनं धन्यवादाः भगिनी. धन्यवादाः. भरणीश्वरी भगिनी. नमस्ते. हाँ. अयनं वर्त्म मार्गात् पन्थानः पदवीं श्रुतिः पदवी श्रुतिः सरणि पदतिः पत्या वर्तन्येकपधीति च अतिपन्थाः सुपन्थाक्ष सत्पथक्षार्चिते ध्वनि वियद्वो विपतः कदत्वा कापदः समाह अपन्दास्त्वपदं तुल्ये शृङ्गाट्
कटकचतुष्पते प्रान्तरं धूर्शून्योत्वा कान्तारं वर्तमदुर्गमम् भगिनी गव्यु भगिनी Yes, ma'am. प्रान्तरं दूरशून्योध्वा प्रान्तरं दूरशून्योध्वा कान्तारं वर्तमदुर्गमम् दुर्गमम् वर्त्मधुर्ममम् गव्यूधिस्त्रीक्रोशयुगं नल्वः किष्कुचतुष्शतम् घट्टापधः संसरणं घण्टापदः संसरणं तत्पुरस्योपनिष्करम् द्वावा पृथिव्यौ रोदस्यौ द्यावा भूमि च रोदसी द्यावा भूमि च रोदसी वावा भूमि च रोदसी भगिनी द्यावा भूमि दीर्घः अस्ति अत्र द्यावा भूमि च रोदसी दिवस् पृथिव्यौ गञ्जातु रुमास्याल्लवनाकरः इति भूमिवर्गः अस्तु धन्यवादः I think there are many who want to chant, so probably we'll have the exercises in the next session. We'll give a chance to all of them today. Those who have chanted, if you can put your hands down, please. Muttu Lakshmi Bhagini. नमस्ते भगिनी नमस्ते एकनिमिषम् वर्गा पृथ्वी पुरक्ष्माभृत् वनौषधिमृगादिभिः ब्रह्मक्षत्रविच्छूद्रैः साङ्गोपाङ्गैरिवोदिताः अथ भूमिवर्गः भूर्भूमिरचलानन्दा रसा विश्वम्भरा स्थिरा धरा धरित्री धरणिः क्षोनिर्ज्या काश्यपी क्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्रा पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरिला कुम्भिनी क्षमा धूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूषक्षारमृत्तिका स्यादूषः भगिनी स्यादूषः अस्तु महोदय क्षम्यतां स्यादूषः क्षारमृत्तिका धन्यवादः भगिनी धन्यवादः अस्तु धन्यवादः अनुराधा भगिनी Anuradha Bhagini, are you able to unmute?
राम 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 भगिनी. एकनिमिषम् एकनिमिषम् from Ushavanusharodvapya, is it? Yes. Yeah? Yes. 1 minute, madam. ऊषवान् ऊषरोद्वाप्यन्यलिङ्गौ स्थलं स्थली भगिनी समानौ. ऊषवानूषरो द्वावप्यन्यलिङ्गौ. Yes, 1 second. Yeah. ऊषवानूषरोद्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वेखिला प्रहते समे त्रिष्वथो जगति लोकः विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छ देशः स्यात् मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः मध्यं विन्ध्यहिमालयोः निवृज्जनपदौ देशविषयौ तूपवर्तनम् निवृज्जनपदौ. Madam, it is padau here. No, please follow what is Okay. here. निवृज्जनपदो देशविषयौ तूपवर्तनम् त्रिष्वा गोष्ठान्नडप्राये नड्वान् नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे. धन्यवादः भगिनी. धन्यवादः. गौरी रंगस्वामी. हाँ. राम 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 भगिनी. राम राम राम. शाद्वलशाद हरिते सजं बाले तु पंकिलः जलप्रायमनूपं स्यात् पुंसि कच्छस्तथा विधः स्त्रीशर्करा शर्करिलः शार्करशर्करावती देश एवादिमावेव मुन्नेयासि कथावती देश एवादिमावेवम् उन्नेयासि कथावती. देश एवादिमावेवम् उन्नेयासि कथावती देशो नद्यम्बुवृष्ट्यम्बु सम्पन्न व्रीहिपालितः स्यान्नदी मातृको देवमातृकश्च यथाक्रमम् सुराज्ञिदेशे राजन्वात् स्यात् ततोऽन्यत्र राजवान् गोष्ठं गोस्थानकं तत्तु गौष्ठीनं भूतपूर्वकम् पर्यन्तभूः परिसरस्येतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुंसकम् अयनम्. धन्यवादः. अशोक गुडसूरकर.
श्रूयते वा महोदय? श्रूयते महोदय। धन्यवाद। अयनं वर्त्म मार्गाध्वन् पन्थान पदवी श्रुति सरणिः पद्धतिः पद्या वर्तन्नेक पदीति च अतिपन्थः सुपन्थाश्च सत्पथश्चार्चिते ध्वनि सॉरी अतिपन्थः सुपन्थाश्च सत्पथश्चार्चिते ध्वनि व्यध्वो दुरध्वो विपता कदध्वा कापता समा अपन्थास्त्वपथं तुल्ये शृङ्गाटकचतुष्पथे प्रान्तरं दूरशून्यो ध्वा कान्तारं वर्त्म दुर्गमं गव्यूति स्त्रीक्रोशयुगं नल्वा किष्कुन् गव्यूति श्रीकुशरोषयुगं नल्वा किष्कूचतुःशतं घण्टापथ संसरणं तत्पुरस्योपनिष्करं द्यावा पृथिव्यो रोदस्यो द्यावा भूमि च रोदसी दिवस पृथिव्यो गंजा तुरोमा शालवणाकरा सॉरी दिवस पृथिव्यो गंजा तु रुमा शालवणाकरा। धन्यवाद। उत्तमं महोदय। मेघराज सिंगी। नमस्कार महोदय। नमस्कार। श्रूयते वा? श्रूयते। वर्गनामानि वर्गाः पृथिवी पुरक्ष्मा भृद् पुरक्ष्मा भृद् वनौषधी मृगादिभिः नृब्रह्मक्षत्रविक्षूद्रैः साङ्गोपाङ्गैरिहोदिताः। भूमिवर्गः भूर्भूमिरचलानन्ता विश्वम्भरा स्थिरा धरा धरित्री धरणिः क्षोणिर्जा काश्यपी क्षितिः क्षोणिर्जा काश्यपी क्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथ्वी क्षावनिर्मेदिनी मही क्ष्मावनिर्मेदिनी मही विपुला गौवरी धात्री गौरीला कुंभिनी क्षमा। एकनिमेषम् पठतु वा? विपुला गौवरी धात्री गौरीला कुंभिनी क्षमा भूतधात्री रत्नगर्भा जगती सागरांबरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूष क्षारमृत्तिका। अस्तु, धन्यवादाः। धन्यवादः। पीके मैथ 1956। नमस्ते। ऊषवानुशरद्वावप्यन्यलिङ्गोऽप्स्थलं स्थली समानौ मरुदधन्वानौ द्वे स्किला प्रते समे श्रिष्वतो जगति लोको विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावस्यास्तु यो वदेः शरावस्यास्तु यो वदेः देश प्राग् दक्षिण प्राच्य उदिश्य पश्चिमोत्तरः प्रत्यन्तो म्लेश देश स्यान् मध्यदेशस्तु मध्यमः आर्यावर्त पुण्यभूमिर्मध्यम हिमलयोः निर्वज्जनपदो देश विषयो तु पवर्तनम् निवृज्जनपदो देश विषयो स्तूपवर्तनम् त्रिष्वा गोष्ठान्नडप्राये
नड्वा नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे। धन्यवादाः महोदय। धन्यवादः। हेमलता शिवराजन्। शाद्वलशादरहितादहरिते सजम्बाले तु पङ्किलः जलप्रायमनूपं स्यात् पुंसि कच्छस्तथा विधः स्त्रीशर्करा शर्करिलः शार्कर शर्करावती देश एवादिद्मावेवम् उन्नेयास्थिकतावती देशो नद्यम्बु वृष्ट्यम्बु सम्पन्नव्रीहिपालितः स्यान्नदी मातृको देव मातृकश्च यथाक्रमम् सुराज्ञिदेशे राजन्वान् स्यात् ततोऽन्यत्र राजवान् गोष्ठं गोस्थानकं तत्तु गौष्ठीनं भूतपूर्वकम् पर्यन्तभूः परिसरः सेतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुण्यपुंसकम् अयनं वर्तमानं। भगिनी अत्युत्तमम्। धन्यवादः। प्रत्यूषाकिनी भगिनी। Pratyusha Kini Bhagini, are you able to unmute? Ram Ram Bhagini. Ram Ram Bhagini. From where should I tell? Ayanam. अयनं वत्ममार्गाध्वपन्थानः पदवीसृतिः सरणिः पद्धतिः पद्या वर्तन्येकपदीति च अतिपन्थाः सुपन्थाश्च सत्पथश्चार्चिते ध्वनि व्यध्वो दुरध्वो विपथः गदध्वा कापथः समाः अपन्थास्त्वपथं तुल्ये शृङ्गाटकचतुष्पथे प्रान्तरं दूरशून्योध्वा कान्तारं वत्मदुर्गमं गव्योतिस्त्रीक्रोशयुगं नल्वः किष्कुचतुश्शतं घण्टापथः संसरणं तत्पुरस्योपनिष्करम् द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमि च रोदसी दिवस्पृथिव्यौ गञ्जातु रुमास्याल्लवणाकरः इति भूमिवर्गः। उत्तमं, very good. We'll do one last round of chanting because I think there are 4 more who are waiting. Shishir Shan Bhog Mahodaya. Ram Ram. Ram Ram Ram. Bhurbhumirachalana. Can you please start from this one? Vargav Prithvi Purakshma Bhrit Vanaushadhi Mrigadibhihi Nribrahma Kshatravidshudraiः सांगोपाङ्गैरिवोदिताः अथ भूमिवर्गः भूर्भूमिरचलानन्त रसा विश्वम्भरा स्थिरा धरा धरित्री धरणिः क्षोणिर्जा काश्यपी क्षितिः
सर्वं सह वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरिला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूषः क्षारमृत्तिका स्यादूषः क्षारमृत्तिका। उत्तमम्, धन्यवादः। अपराजिता भगिनी, did you chant? No, I didn't get chance yet. Okay. उर्वरा सर्वसस्याढ्या स्यादूषः क्षारमृत्तिका द्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वेखिला प्रहते समे त्रिष्वथो जगति लोको विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छदेशस्यान्मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिर्मध्यं विन्ध्यहिमालयोः निवृज्जनपदो देशविषयौ तु पवर्तनं दृष्ट्वा गोष्ठान्नरप्राये नड्वान्नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे। Can you do another 5? शाद्वलः शादहरिते सजम्बाले तु पङ्किलः जलप्रायमनूपं स्यात् पुंसि कच्छस्तथाविधः स्त्रीशर्करा शर्करिरः शार्करः शर्करावती देश एवादिमावेव मुन्नेयासि कथावती देशो नद्यम्बुवृष्ट्यम्बुसम्पन्नव्रीहिपालितः। धन्यवादः। एंड्रयू हिल्लम महोदय। नमस्ते भगिनी। नमस्ते महोदय। Yes, please start from here and you can go to the end. Okay. देशो नद्यम्बुवृष्ट्यम्बुसम्पन्नव्रीहिपालितः स्यान्नदीमात्रको देवम् आत्रकश्च यथाक्रमम्। महोदय, Yes. देवमातृकश्च. It is not Okay. devam atrukascha, devamatrukascha. स्यानदीमात्रको देवमात्रकश्च यथाक्रमम् सुरानिदेशे राजन्वान् स्यात् ततो यत्र राजवान् गोष्ठङ्गोस्थानकं तत्तु गौष्ठीनं भूतपूर्वकम् पर्यन्तभूः परिसरः सेतुरालौ स्त्रियां पुमान् वामदूरश्च नाकुश्च वल्मीकं पुनपुंसकम् अयनं वर्त्मवा मार्गाद्वपन्थानः पदवीसृतिः सरणिः पद्धतिः पद्या वर्तन्ये कपदीति च अतिपन्था सुपन्थाश्च सत्पथश्चार्चिते ध्वनि व्यध्व दुरध्व विपतः कदध्वा कापतः समाः अपन्थास्त्वपतं तुल्ये शृङ्गाटकचतुष्पथे प्रान्तरं दूरशून्योद्वा कान्तारं वर्त्मदुर्गमम् गव्यूतिस्त्रीक्रोशयुगं नल्वा किष्कुचतुश्शतं घण्टापतः संसरणं तत्परस्योपनिष्करं द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमि च रोदसी दिवस पृथिव्यौ
दिवस पृथिव्यौ गंजातु रुमास्याल्लवणाकरः. Oh, thank you, Bhagini. This is my first time, so I'm just sight reading now, sir. Oh, very nice. Very, it's very clear. So even I had, I think I saw your name the first time today. So Yes, sir. Thank you, sir. Dhanyavada. Uttamam, uttamam. Dhanyavada. Very happy to see people, youngsters to the seniors reciting very nicely. सर्वेभ्यः धन्यवादाः. अस्तु. स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः. गोब्राह्मणेभ्यः शुभमस्तु नित्यं. लोकाः समस्ताः सुखिनो भवन्तु. लोकाः समस्ताः सुखिनो भवन्तु. धन्यवादाः सर्वेभ्यः.